we present you the legendary story of Kalya Mardan. एषा कथा श्रीकृष्णस्य अद्भुतं साहसं प्रदर्शयति यत्र सः काल्यं विषधरं नागं पराजित्य यमुनायाः जलं विषमुक्तं करोति. This play is a powerful reminder of how the virtuous always triumphs over evil, restoring balance and peace in the world. अधुना सर्वे मिलित्वा अस्माकं छात्राणां प्रशंसा कुर्मः. Enjoy the performance. यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे सम्भवामि युगे युगे. कदाचित् द्वापर युगे मथुरा नगरे उग्रसेनस्य पुत्रः कंसः राजा बभूव. सः अत्यन्तं क्रूरः तथा निर्दयी आसीत्. तस्मिन् नगरे देवकी नाम्ना कुमारी वसुदेवस्य पत्नी अभवत्. तयोः विवाहे सत्याकाशवाणी अभवत्. देवक्याः अष्टम गर्भे पुत्रस्य जन्मं भविष्यति. यो कंसं हन्ता भविष्यति. यो कंसं हन्ता भविष्यति. वसुदेवः अष्टम गर्भे गर्भितं पुत्रं नीत्वा गोकुलं गच्छति. वसुदेवः स्वपुत्रं गोकुलं नीत्वा यशोदयाः समीपे स्थापयित्वा तत् रुदन्तीं कन्याकां स्वीकृत्य पुनः मथुरां प्रत्यागच्छति स्म. सर्वे शृण्वन्तु, महाराज कंसः आगच्छति. कुत्रास्ति नवजात शिशु कन्या. एषा मां नाशयिष्यति. निश्चितः एव कृष्णेनैव भविष्यति. यः गोकुले अस्ति त्वं यत्र कुत्रापि गच्छतु तव मरणं तु निश्चितः एव. मम नाशः मम मदनम्. अहं सर्वशक्तिमान् अस्मि. कोऽपि मां नाशयितुं नैव शक्नोति. अस्ति कोऽपि यः मां मारयिष्यति. अरे दुष्टकंसः, ईशा न जानाति. कृष्णः तु सर्वत्र अस्ति. आन्तरिकदृष्ट्या पश्यामश्चेत् तं द्रष्टुं शक्नुमः.
पश्यन्तु भगवान् विष्णुः कृष्णावतारी साधारण बालक सदृशः यमुना नदी तीरे स्वसखाभिः सह कथं खेलति। तिष्ठ तिष्ठ अहं कन्दुकम् आनयामि। अस्तु। तिष्ठ तिष्ठ लघुप्रधान तिष्ठ। लल्ला ईश्वरस्य कृते अस्मात् वृक्षात् अवतरतु, नो चेत् त्वं नद्यां पतिष्यसि। काका अहं नद्याम् एव कूर्दितुं गच्छामि। किम् उक्तवान्? नद्यां कूर्दिष्यसि? किं त्वं मजितुमिच्छसि? न अस्माकं कन्दुकं तत्र पतितम्, अहं तत् निष्कासयितुं गच्छामि। न लल्ला, त्वं किमपि न जानासि। काल्यानाग सर्पराज तत्र तिष्ठति। आगच्छ काना आगच्छ। आगच्छ काना आगच्छ, वयं कन्दुकं न इच्छामः। भूमित्राणि तव सेनापति कस्यापि सर्पस्य भयात् पुनः न आगमिष्यसि। अहं किं करोमि पश्यन्तु। नंद महाराज, नंद महाराज, नंद महाराज। किम् अभूत्? महाराज, कृष्ण यमुना नद्याम् अन्तः प्रविशति। शीघ्रम् आगच्छतु। चलन्तु सर्वे। एवमुक्त्वा सर्वे यमुना नदीं गच्छन्ति। एवं च कृष्ण यमुना नद्याः अन्तः प्रविशति। हे बालकः, त्वं कुतः अत्र आगतः? मम कन्दुकम् अत्र पतितम्, अहं तत् नेतुम् आगतः। कीदृशं कन्दुकम्? एतादृशा लघुक्रीडा कन्दुकम्। भो बालकः गजः, यदि अत्र पतति तथापि नागविषेण तस्य नाशः भवति। न जाने कथं त्वम् अधुना अपि जीवितः इतः प्रत्यागच्छतु। यदि अहं रिक्तहस्तेन प्रत्यागच्छामि तर्हि मम मित्राणि कथं क्रीडिष्यन्ति? क्रीडनार्थं तुभ्यम् अन्यत् कन्दुकं मिलिष्यति, किन्तु नागराजस्य क्रोधात् कः त्वं रक्षिष्यति बाल? त्वं माता? अहं? परन्तु नागराजात् त्वां रक्षिष्यामि। बालकः किमर्थं प्राणहानिं कर्तुं प्रवृत्तः अस्ति? एतादृशा मृदुदेहं क्षणमात्रेण भस्मं भविष्यति। अरे पुत्र, बालहटस्य समयः नास्ति। मम उपरि दया मा कुरु नागराणि। सा अस्माकं वृन्दावनं विस्मयं कृतवान्। तेन यमुना नदी विषेण दूषितं कृतम् अस्ति। अद्य अहं तम् इतः बहिः निष्कासयितुम् आगतः। कः अस्ति यः मम विश्रामे त्रुटिं साधयति? कथम् एषः जीवितः अत्र आगतवान्? एनं कः अत्र आनीतवान्? कोऽपि अज्ञातः बालकः अस्ति। अहमेतं न जानामि। स्वामी, एषः स्वयमेव अत्र आगतवान्। तस्य त्रुटिं क्षमस्व। क्षमा? क्षमा अस्माकं स्वभावविरुद्धम् अस्ति। एषः तु स्वयमेव कालस्य ग्रासं भवितुम् आगतः। त्वं कः असि? अहं कृष्णः अस्मि। कृष्णः? कः कृष्णः? स कृष्णः यः कालस्य अपि कालः तथा मृत्युः अस्ति। स कृष्णः यः भवत् सदृशस्य दुष्टस्य नाशार्थं पृथिव्याम् अवतरतः। मां परिचिनोत् सर्पराज, तव दुष्कृतानि त्वमेव भक्षयिष्यति। एतस्य पूर्वम् एव अहम् एकम् अवसरं ददामि, यत् त्वम् अहङ्कारं त्यक्त्वा सत्हृदयेन मम शरणम् आगच्छतु। अहं त्वां सर्वपापात् विमोचयिष्यामि, क्षमयिष्यामि च। त्वं मां दयायाः याचनां कर्तुं वदसि? माम्? अस्मिन् समये भवतः जीवनं तु मम दयायाः आश्रितं वर्तते। पश्यतु, यदा कालः कस्यचित् जीवस्य शिरसि भ्रमति तदा तस्य बुद्धिः स्वयमेव दूष्यति। पश्यतु मृत्युः कथम् आगच्छति। वस्तुतः मृत्युः इदानीं भवतः पुरतः स्थितः। मूर्ख सत्, अधुना अपि समयः मम शरणम् आगच्छतु।
तव शरणं गच्छामि। बहु अभवत्, अधुना तव अन्तिम समय आगतः। उत्तिष्ठ। उत्थातुं नैव शक्नोमि, नेत्रोयोः पुरतः अन्धकार प्रतीयते। क्षमां याचे, मम पतिः उपरि दयां कुरु। यदि माता उक्तवान् तर्हि मम पतिं रक्षयतु। स्वामी प्रभु शरणम् आगच्छतु। एतान् नमतु अभिवादयतु च। त्राहि मां, हे देव, शरणागतोऽस्मि, रक्ष माम्। तथास्तु, गच्छ सर्पराज, अहं तुभ्यं प्राणदानं ददामि, परन्तु एकेन शर्तेन यद् भवान् एतत् स्थानं त्यक्त्वा यमुना मार्गेण मध्ये स्थितं द्वीपं गमिष्यति, यद् महासर्पाणां निवासस्थानम् अस्ति। परन्तु कृष्ण, विषं विना एषः असमर्थः अस्ति। कथम् एषः अस्मान् रक्षयिष्यति? तत्र गरुडा अपि अस्ति। स गरुडः अस्मान् जीवितुं न दास्यति। यमुनाकुण्डे गरुडा आगन्तुं न शक्नोति। अतः स्वप्राणां रक्षयितुं वयम् अत्र आगतवन्तः। चिन्ता मा कुरु, अधुना गरुडः युष्माकं किमपि न करिष्यति। अधुना तव उपरि मम चरणधूलिम् अस्ति, यद्दृष्ट्वा स त्वां प्रणामं करिष्यति। गच्छ मातः, रमणीकद्वीपे स्वपत्या सह निर्भयं विहारं करोतु। उत्तिष्ठ कालिया, अधुना मां बहिर्नीत्वा चलतु। आगच्छन्तु स्वामिन्। जिस प्रकार बालकृष्ण के द्वारा कालिया का दमन बुराई के ऊपर अच्छाई की विजय प्राप्त करने का प्रतीक है, उसी प्रकार हमें भी अपनी आंतरिक शक्ति को जगाकर अपने अंदर की नकारात्मकता पर विजय प्राप्त करनी चाहिए। अर्थात जब व्यक्ति शारीरिक, मानसिक तथा आत्मिक दृष्टि से जाके एक होता है तो उसमें देव शक्ति का प्रादुर्भाव होता है। कृष्णं वन्दे जगद्गुरुं वन्दे कृष्णं